सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। षोडशे शतके केरले पून्तानः नाम कश्चन गुरुवायूरुप्रदेशभक्तः वसति स्म। तस्य भागवतपुराणं श्रुत्वा जनाः नितरां सन्तुष्टाः भवन्ति स्म। एकदा पून्तानः कोट्टियूरुस्थं शिवमन्दिरम् आगत्य भागवतपुराणम् आरब्धवान्। भगवते दशमस्कन्धे षष्टितमे अध्याये कृष्णरुक्मिणीसंवादः अस्ति। तत्सम्बद्धा कथा अत्याकर्षिका। पून्तानः तां पठित्वा अर्थं विवृत्य अग्रिमे दिने यत् पठनीयं तस्य स्मरणाय एकं पुटचिह्नं संस्थाप्य मन्दिरात् निर्गतः। परन्तु आश्चर्यं नाम अग्रिमे दिने तस्य अध्यायस्य आरम्भे एव तत् पुटचिह्नं दृष्टम्। अतः पुनः एकवारं षष्टितमः अध्यायः एव तेन पठितः। एवम् अवशिष्टेषु दिनेषु अपि तेन सह एव कथाभागः पुनः पुनः पठितः। अन्तिमे दिने पारायणं समाप्य पून्तानः मन्दिरात् निर्गतः। नदीं तीर्त्वा सः स्मृतवान् यत् भागवतपुस्तकं मन्दिरे एव अस्ति इति। अतः सः त्वरया पुस्तकम् आनेतुं मन्दिरं प्रति गतः। मन्दिरस्य द्वारं पिहितम् आसीत्। मन्दिरस्य अन्तः तेन भागवतपठनध्वनिः श्रुतः। कवाटं किञ्चित् अपसार्य सः मन्दिरस्य अन्तः दृष्टिं प्रसारितवान्। तत्र भगवान् महेश्वरः एव भागवतं पठन् तेन दृष्टः। पार्वतीदेवी भूतगणैः सह भागवतश्रवणं कुर्वती आसीत्। पठनस्य अनन्तरं महेश्वरः पार्वतीम् अपृच्छत्, मम भागवतपारायणं भवत्यै अरोचत किम् इति। तदा देवी अवदत्, पारायणम् उत्तममेव आसीत्, परन्तु पून्तानस्य पारायणम् इतोपि मधुरतरम् इति। महेश्वरः पुनः अवदत्, आम् सत्यं, मयापि पून्तानस्य पारायणं श्रुत्वा अत्यन्तम् आनन्दः अनुभूयते स्म। अतः एव प्रतिदिनम् एकस्य एव अध्यायस्य आरम्भे पुनः पुनः अहं पुटचिह्नं स्थापितवान् इति। एतत् श्रुत्वा पून्तानः पुलकाङ्कितः भूत्वा, हे देव, हे कृष्ण इति उच्चैः अवदत्। तच्छ्रुत्वा तस्य उपस्थितिं ज्ञात्वा पार्वतीपरमेश्वरौ तम् आशिषा अनुगृह्य ततः अदृश्यतां गतवन्तौ।